गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन् नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरि ओम् शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या तैषः शिवतमा शिवं बभूवते धनुः शिवा शरव्याय तव तया नो रुद्रमृडया या ते रुद्र शिवा तनोरघोरा पापकाशिनी तया स्तनुवाशन्तमय गिरिशन्थापि चाकशी यामिषुं गिरिशन्तहस्तेऽपि भष्यस्तवे शिवां गिरित्रतां कुरु माहि गुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाचा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्याभिषक् अहेगश्च सर्वान् जम्बयन् सर्वास्य यातो धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागं रुद्र अभितो दिक्षश्रुता सहस्रशो वैशाखं हेडयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादशन्नदशन्नदार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च तन्वनस्त्वमुभयोरात्मियोर्जां यास्तते हस्त इषवः पराता भगवो वप अवतत्यतनुस्त्वगं सहस्राक्षशतेषु ते निषेरशल्यानां मुखा शिवो नः सुमना भव विज्यं धनुः कपर्दिनो विशल्यो बाणवागम् उत अनेशन्नस्येषव आपुरस्य निषङ्गते या ते हेतिर्मेडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतः स्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय दृष्टवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते तन्मनो हेतिरस्मान् वृणक्तु विश्वतः अतो यैषुतिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पतीनां पतये नमो नमो बब्लुषाय विभ्यातिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्याय जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सोताय हन्त्याय वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय शरीणां पतये नमो नमः उच्छर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्तवीताय धावते सत्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः
ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायोनां पतये नमो नमः निचेरवे परिचरायारण्यानां पतये नमो नमः सृक्खावेभ्यो जिगागं सद्भ्योमुष्णतां पतये नमो नमोऽसि मद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वावेभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः शिष्टद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो श्वपतिभ्यश्च वो नमः नमः आभ्यादिनीभ्यो विवेद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तृगंहतेभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतेभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतेभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः शुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पृष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयुभ्यः श्वनेभ्यश्च वो नमो नमः श्वभ्यः श्वपतेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः गिरिशाय च शिपिविष्टाय च नमः मीडुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेयसे च नमः वृद्धाय च समृद्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शेभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमः जगन्याय च बुद्न्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाश्रताय च नमः शोराय चापभिन्दते च नमः वर्मिणे च वरुतिने च नमः भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमः दृष्टवे च प्रमृषाय च नमः धोताय च प्रहिताय च नमः निषङ्गिणे च श्रुतिमते च नमः श्रेष्ठे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोत्याय च सरस्याय च नमः नाथ्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वश्याय च वश्याय च नमः मेघ्याय च विद्युत्याय च नमः हीध्रियाय च तप्याय च नमो पात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तुपाय च ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वदाय च दोरे वदाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कौर्याय च नमः भार्याय च भार्याय च नमः
प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रबाह्याय च नमः हिरण्याय च प्रपत्याय च नमः किगंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेक्याय च नमः काट्याय च गक्वरिष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागं सव्याय च रजस्याय च नमः षष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्व्याय च नमः पर्ण्याय च पर्णशद्याय च नमः पगुरमाणाय चाभिघ्नते च नमः आकितते च प्रक्षितते च नमः पकिरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षेणकेभ्यो नमः विजन्वक्तेभ्यो नमः निर्रतेभ्यो नमः आमिवक्तेभ्यः द्रापेयन्दसस्पथे दरिद्रन्नीललोहित येषाम् पुरुषाणामेषाम् पशूनामाभिर्मा रोमो येषाम् किञ्चनाममत याते रुद्र शिवा तनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागम् रुद्रस्य तवसे कपर्धिने शतीराय प्रभरामहे मते यथा नः शमसद्विपदे चतुष्पदे विश्व पुष्टम् ग्रामे अस्मिन्ननातुर मृढानो रुद्रोतनो मयस्कृते क्षतीराय नमसा विधेमते यच्चम् च योश्चमनुराय चे पिता तदश्याम तव रुद्र प्रणीता मानो महातमुतमानो अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानो वदे पितरम् मोतमातरम् प्रियमानस्तनुवो रुद्ररीरिषः मानस्तोके तनयमान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रपामितो वधीरविष्मन्तो नमसा विधेमते आराते घोग्नौ तपोरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्त रक्षा च नोति च देव भूयदा च न शर्म यच्च द्विबर्हाः सुहि श्रुतम् गर्तसदम् युवानम् मृगन्न भीममुहन्तुमुग्रम् मृडा चरित्रे रुद्रस्तवान अन्यन्ते अस्मन्निपपन्तु सेनाः परिणो रुद्रस्य हेतर्वृणक्तु परित्वेषस्य दुर्मतेरगायोः अवस्थिरामकवद्भ्यस्तनुष्वमीवस्तोकाय तनयाय मृडय मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायितन्निधाय कृत्यम् वसान आचर पिनाकम् बिभ्रदागहे विकिरीदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निपपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृतिः सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् तेषागुम् सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवादि नीलग्रीवाशितिकण्ठा शर्वादः क्षमाचराः नीलग्रीवाशितिकण्ठादिवगुम् रुद्रा उपश्रिताः ये वृक्षेषु सस्पेञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्नेषु विविद्यन्ति पात्रेषु पिबतो जनानम् ये पताम्बतिरक्षायलभृता यव्युतः ये तीर्थानि प्रचरन्ति शिखावन्तो निषङ्गिनः य एतावन्तस्तवो यागुंसश्च दिशो रुद्रावितस्थिरे तेषागुम् सहस्रयोजने वदन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यामेऽन्तरिक्षे हे दिवीयेषामन्नम् वातो वर्षमिषवस्तेभ्यो दश प्राची दश दक्षिणा दश प्रतीचेदशोदीचेदशोर्वास्तेभ्यो नमस्ते नो मृडयन्तु तय्यम् दुष्मो यस्तनो वेष्टितम् भोजम् मे ददामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीय मामृतात् यो रुद्रो अग्नौ यो अप्सु य औषधीषु यो रुद्रो विश्वभुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमयुतम् पाशा मृत्यो मत्यायान्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रोमाभिशान्तकः तेनानेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाये तमुष्टीयः सुषुसुदन् वायो विश्वस्य क्षेतिवेषजस्य यक्ष्वा महेशो मनसाय रुद्रम् नमो विदेवम् सुरम् दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्ववेशजोऽयम् शिवाभिमर्शनः ॐ शान्तिः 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 ॐ अग्ना
विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नैर्वाचेभिरागतम् वाचश्च मे प्रसवश्च मे प्रयतेश्च मे प्रसितेश्च मे धीतेश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतेश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सश्च मे चित्तं च मातीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मोजश्च मे सहश्च मायश्च मे जरा च आत्मा च मे तनश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे ज्येष्ठं च माधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे जनं च मे वशश्च मे त्वशश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिषमाणं च मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्य च मे सुखं च मे सुपतं च मरुद्धं च मरुद्धश्च मे क्लृप्तं च मे क्लृप्तश्च मे मतश्च मे सुमतश्च मे क्षं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सामनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातं च मे सश्च मे प्रसश्च मे शीलं च मे लयश्च मरुत्तं च मे मृत्तं च मे यक्ष्मं च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुचा च मे सुधिरं च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च महोद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे अन्नं च मे क्षश्च मे बृहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुक्ताश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे नभश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिर्यश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे तृपश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे विरुधश्च मे औषधयश्च मे कृष्णपत्यं च मे कृष्णपत्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तं वित्तं च मे वित्तश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे हेमश्च मे हितिश्च मे घतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वर्णश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे दाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे अश्विनाव च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अंतरिक्षं च मे इन्द्रश्च मे द्यावश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगंशश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मे उपागंशश्च मे अन्तर्यामश्च मे आइन्द्रवायवश्च मे मैत्रावरुणश्च मे अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मे आग्रणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्रहाश्च मे तिग्राह्याश्च मे आइन्द्राग्नश्च मे वैश्वदेवश्च मे मत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्निवदश्च मे हायोजनश्च मे इद्मश्च मे भर्गश्च मे वेदिश्च मे दिष्ण्याश्च मे सुजश्च मे तमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे दिशमणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभुट्ट मे आर्मणीयश्च मे आग्नेयध्रं च मे हविर्गानं च मे गृहाश्च मे सुदश्च मे पुरोडाशाश्च मे पचताश्च मे वाभृतश्च मे स्वगाकारश्च मे अग्निश्च मे कर्मश्च मे
अग्न्यश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्याश्च मे शक्वरी रङ्गोलयोधिषश्च मे यज्ञेन कल्पन्तां मृक्च मे सामश्च मे सोमश्च मे यजश्च मे दीक्षा च मे तपश्च मे ऋतश्च मे भृतं च मे होरात्रयोर्वृष्ट्यपृथदतन्तरे च मे यज्ञेन कल्पेतां कृपाश्च मे वत्साश्च मे द्रविश्च मे द्रवी च मे दित्यवाच मे दित्यौही च मे पञ्चाभिश्च मे पञ्चाभी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तोर्यवाच मे तोर्यौही च मे पष्टवा च मे पष्टौही च मे उक्षा च मे वशा च मे ऋषभश्च मे वेह च मे नङ्गवा च मे धेनुश्च मायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतागं श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे त्रिशश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुष्षष्ट मे अष्टा च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च पिजश्च कृतश्च सुवश्च ऊर्ध्वा च विष्ण्यश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च ओमिदादे बहुर्मनोर्यज्ञमीर्बृहस्पति रुक्था मधानि स्यगं शिषद्विषे देवासोक्तवाच पृथिवीमातर्मामाहिगं शिर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवावन्त शोभाय पितरोऽनुमदन्त ॐ शान्ति शान्ति शान्तिः ॐ अहं रुद्रेभिर्वसोभिश्चराम्यहमादित्यै ऋतविश्वदेवैः अहं मित्रावरुणोभा बिभर्म्यहमीन्द्राग्नि अहमश्विनोभा अहं सोमामानसं बिभर्म्यहं त्वष्टारमुतपोषणं भगम् अहं दाधामि द्रवीणं हविष्माते सुप्राव्ये यजमानाय सुन्मते अहं राष्ट्री संगमानि वसोनां चिकितुषी प्रथम यज्ञियानां तां मा देव व्याददुः पुरुत्रा बोरेस्तात्रां बोर्यां वेशयन्ति मया सोऽन्नामत्तीयो विपश्याति यः प्राणीति ययीं शृणोत्युक्तम् अमन्तवोमान्त उपक्षियन्ति श्रुते श्रोतश्रद्धिवं ते वदामि अहमेव स्वयमिदं बाधामि जुष्टं देवेभिरुतमानो शेभिः यं कामयेतं तामुग्रं कृणोमीतं ब्रह्माणं त्रमशिं तं सोमेदाम् अहं रुद्राय धनुरातानोमि ब्रह्मद्विषे शरावेहन्तवाहो अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरामस्य मूर्धन् मम योनिरप्स्व अन्तः सामुद्रे ततो वितिष्ठे भुवनानो विश्वोतामोऽम्यं वश्मनोपस्पृशामि अहमेव माता इव प्रभाम्यारभामाण भुवनानि विश्वा परो दिव पर एण पृथिव्यै तावाति महिना सम्बाभूव ॐ शान्ति शान्ति शान्तिः ॐ
तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीं स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति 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 सहस्रशीर्ष पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपाद्यस्यामृतं दिवि त्रिपाद्धूत्व उद्धैत्पुरुषः पादोऽसेहात्मवात् पुनः ततो विश्वं व्यक्रामत शासनानशने अपि तस्मात् विराट जायत विराजो अधिपौरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज ग्रीष्म इत्मशरद्दविः सप्तास्यासन् परिदयः त्रिसप्तः समितकृताः देवा यज्ञन्तन्वानाः अपग्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्राक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संवृतं वृषदाजं पशोगश्चागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जङ्गिरे छन्दागुंसि जङ्गिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा जायन्त ये खेचोभयादतः गावो जङ्गिरे तस्माज्जाता अजावयः यत्पुरुषं व्यदतुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहो गावोरोपादावुच्यते ब्राह्मणस्य मुखमासीत् बाहुराजनयकृतः ओरो तदस्य यद्वैश्यः पद्म्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुषोयो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोऽव्यौ समवर्तत पद्म्यां भूमिर्दिशः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवधन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्य सन्ति देवाः ॐ तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये
दैवीं स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति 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 सहस्रशीर्ष पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागश्च पौरुषः पादोऽस्य विश्वा भूतानि त्रिपाद्यस्यामृतं दिवि त्रिपाद्धूर्ध्व उद्धैत्पुरुषः पादोऽसेहात्मवात् पुनः ततो विश्वं व्यक्रामत शासनानशने अपि तस्मात् विराट जायत विराजो अधिपौरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाजं ग्रीष्म इत्मशरद्दविः सप्तास्यासन् परिदयः त्रिसप्तः समितकृताः देवा यद्यज्ञं तन्वानाः अपज्ञन् पुरुषं पशुं तं यज्ञं बर्हिषि प्राक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद् यज्ञात् सर्वहुतः संवृतं पृषदाजं पशोगश्चागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद् यज्ञात् सर्वहुतः ऋचः सामानि जङ्गिरे छन्दागुंसि जङ्गिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा जायन्त ये खेचोभयादतः गावो जङ्गिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिता व्यकल्पयन् मुखं किमस्य कौबाहो गावोरोपादावुच्यते ब्राह्मणस्य मुखमासीत् बाहुराजनयकृतः ओरो तदस्य यद्वैश्यः पद्म्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुषोऽयो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोऽव्यौ समवर्तत पद्म्यां भूमिर्दिशः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवधन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्य सन्ति देवाः सहना भवतु सहना भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं
विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमानित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्थिद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायण परः नारायण परब्रह्म तत्त्वं नारायण परः नारायण परो ध्याता ध्यानं नारायण परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेन्तं विश्वशम्भवं पद्मकोशप्रतीकाशगं हृदयं चाप्यधोमुखम् अतो निष्ठ्यापितस्त्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं शिलाभिस्तो लम्बत्याकोशसन्निभं तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाचीर्विश्वतोमुखः सोऽग्रभुग्वीभजन्तिष्ठ नाहारमजरः कविः तीर्यघूर्ध्वा मदशायि रश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनीर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था द्विद्दिलेखेव भास्वरा नीवारशोकवतन्वी पीताभास्वतन्यूपमा तस्या शिखाय मध्ये परमात्मा व्यवस्थितः स ब्रह्मः स शिवः स हरिसेन्द्र सोऽक्षरः परमस्वराट् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ शान्तिः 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 जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात् यज्ञिः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पुश्च पृथ्वे बहुलान उर्वे भवातोकायतनयाय शय्यो विश्वानि नो दुर्गः जातवेदस् सिन्धुन् न नावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं भोद्यविता तनोनां पृतनाजितगं सहमानमुग्रमग्निगं भुवेम परमात् सदस्तात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात् यज्ञिः प्रत्नाशिकमीड्यो अध्वरेषु सना च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्
पिप्रयस्वास्मभ्यञ्जसौ भगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तपेन्द्रविष्णु रणुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोकैकमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् जातवेदसे सुनवामसो ममराति यतो निदहाति वेद स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात् यज्ञिः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पुश्च पृथ्वे बहुला न उर्वे भवातोकायतनयाय शय्यो विश्वानि नो दुर्गः जातवेदस् सिन्धुन् न नावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं भोद्यविता तनूनां पृतनाजितगं सहमानमुग्रमग्निगं हुमेम परमात् सदस्तात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात् यज्ञिः प्रत्नाशिकमीड्यो अध्वरेषु सना च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्जसौ भगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तपेन्द्रविष्णु रणुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोकैकमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणं हविरासं जुहोतन यस्य भान्ति रश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा सा कृत्तिकाभिरपि संवसानः अग्निर्नो देवसुविते दधातु प्रजापते रोहिणी वेतु पत्नी विश्वरूपा बृहती चित्रभानुः सा नो यज्ञस्य सुविते दधातु यथा जीवेम शरदः सवीराः रोहिणी देव्युदगात् पुरस्तात् विश्वरूपाणि प्रतिमोधमाना प्रजापतिगं हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् सोमो राजा मृगशीर्षेण आगन्न शिवं नक्षत्रं पियमस्य धाम आप्यायमानो बहुधा जनेषु रेतः प्रजां यजमाने ददातु यत्थे नक्षत्रं मृगशीर्षमस्ति प्रियगुं राजन् प्रियतमं प्रियाणां तस्मै ते सोमहविषा विधेम शन्न एधि द्विपदेशं चतुष्पदे आर्द्रया रुद्रः प्रथमान एति श्रेष्ठो देवानां भतिरग्नियानां नक्षत्रमस्य हविषा विधेम मानः प्रजागुं रीरिषन्मोत वीरान्
हेति रुद्रस्य परिणो वृणक्तो आर्द्रा नक्षत्रं जुषतागुं हविर्नः प्रमुञ्चमानौ दुरितानि विश्वा अभागशगुं सन्नुदतामरातिम् पुनर्नो देव्यतिथि स्पृणोतो पुनर्वसूनः पुनरेतां यज्ञम् पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो हविषा यजामः एवान देव्यतिथिरनर्वा विश्वस्य भर्त्री जगतः प्रतिष्ठा पुनर्वसु हविषा वर्धयन्ति प्रियं देवानामप्येतुपातः बृहस्पतिः प्रथमं जायमानः तिष्यं नक्षत्रमभिसम्बभूव श्रेष्ठो देवानां पृतनासु जिष्णोः दिशो नु सर्वो अभयन्नो अस्त तिष्यः पुरस्तादुतमद्यतो नः बृहस्पतिर्नः परिपातु पश्चात् भादतान्वेषो अभयं कृणुतां सुवीर्यस्य पतयस्याम इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्रेषा येषमनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि उपहूताः पितरो ये मघासो मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमागमिष्टाः स्वधाभिर्यज्ञं प्रयतं जुषन्तां ये अग्निदग्धा येऽग्निदग्धाः ये मुल्लोकं पितरः क्षियन्ति यागुंश्च विद्मयागुम् ऊचन प्रविद्म मघासो यज्ञगुं सुकृतं जुषन्ताम् गावां पतिः फल्गुनीनामसि त्वं सदर्यमन्वरुणमित्रचारो तं त्वा वयगुं सनितारगुं सनीनां जीवा जीवन्तुमुपसंविशेम येनेमा विश्वा भुवनानि सञ्चिता यस्य देवा अनुसन्यन्ति चेतः आर्यमा राजा जरस्तु विश्मान् फल्गुनीनां वृषभो रोरिवीति श्रेष्ठो देवानां भगो भगासे तत्त्वा विदु फल्गुनीस्तस्य वित्तात् अस्माभ्यं क्षत्रमजरगुं सुवीर्यं गोमदश्व वधुपसन्नुदेह भगोः दाता भग इत्र धाता भगो देवी फल्गुनीराविवेश भगस्ते तं प्रसवं खमेम यत्र देवैः सधमाधं मदेम आयातो देवस वितोपयातो हिरण्ययेन सुवृता रथेन वहन् हस्तघं सुभगुं विद्मनापसं प्रयञ्चन्तं पपुरिं पुण्यमञ्च हस्त प्रयञ्च त्वमृतं वसीयः दक्षिणेन प्रतिगृह्णीमयेनेत् धातारमध्य सविता विधेय यो नो हस्ताय प्रसुवाति यज्ञम् त्वष्टा नक्षत्रमभयेति चित्रां सुभगुं ससुं युवतिगुं राचमानां निवेशयन्नमृतान्मर्त्यागुंश्च रूपाणि पिगुंशन् भुवनानि विश्वा
तन्नः स्पष्टा तदुचित्रा विचष्टां तन्नक्षत्रं भूरिधा अस्तु मह्यं तन्नः प्रजां वीरवतीगुं सनोतु गोभिर्नो अश्वै समनक्तु यज्ञं वायुर्नक्षत्रमभयेति नष्ट्यां तिग्मशृङ्घो वृषभोरोरुवाणः समीरयन् भुवनामातरिष्वा आपद्वेषागुंसि नुदतामरातिः तन्नो वायुस्तधु निष्ट्या शृणोतु तन्नक्षत्रं भूरिदा अस्तु मह्यं तन्नो देवासो अनुजानन्तु कामं यथा तरेम दुरितानि विश्वा दूरमस्मच्चत्रभो यन्तु भीताः तदिन्द्राग्नी कृणुतां तद्विशाखे तन्नो देवानुमदन्तु यज्ञं पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नी भुवनस्य गोपौ विषुच शत्रुनपबाधमानौ उपक्षुदन्नुदधामरातिं पूर्णां पश्चादुतपूर्णां पुरस्तात् उन्मद्यतः पौर्णमासी जिगाय तस्यां देवा अधिसंवसन्तः उत्तमेनाक इह मादयन्तां पृथ्वी सुवर्चा युवती सजोषाः पौर्णमास्युदकाच्छोभमाना आप्याययन्ति दुरितानि विश्वा उरुं दुहां यजमानाय यज्ञम् हृद्या स्म हव्यै नमसोपसद्यै मित्रं देवं मित्रदेयं नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सविराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति तद्वदन्ति तन्मित्रम् एति पतिभिर्देवयानैः हिरण्यैर्वर्ततैरन्तरिक्षे इन्द्रौ ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रं वृत्रतुर्ये ततार तस्मिन् वयम् अमृतं दुहानाः क्षुद्धन्तरेम दुरितिं दुरिष्टिं पुरन्दराय वृषभाय धृष्णवे अषाढाय सहमानाय मीढुषे इन्द्राय ज्येष्ठामधुमद्दुहाना उरुं कृणोतु यजमानाय लोकम् मूलं प्रजां वीरवतीं विधेय पराचेतु निर्ऋतिः पराचा गोभिर्नक्षत्रं पशुभिः समक्तम् अहर्भूयाद्यजमानाय मह्यम् अहर्नो अद्य सुविते ददातु मूलं नक्षत्रमिति यद्वदन्ति पराचीं वाचा निर्ऋतिं नुदामि शिवं प्रजायै शिवमस्तु मह्यम् या दिव्या आप पयसा सम्बभूवुः या अन्तरिक्ष उत पर्थिवीयाः या सामाषाढा अनुयन्ति कामम् तान आपश्यगुंस्यो न भवन्तु याश्च कूप्या याश्च नाद्या समुद्रिया याश्च वैशन्तीरुतप्रासचीर्याः या समषाढा मधुभक्षयन्ति तान आपश्यगुंस्यो न भवन्तु तन्नो विश्वे उपशृण्वन्तु देवाः ततषाढा अभिसंयन्तु यज्ञम् तन्नक्षत्रं प्रतथां पशुभ्यः ऋषिर्वृष्टिर्यजमानाय कल्पतां
शुभ्रा कन्या युवतय सुपेशसः कर्मकृतः सुकृतो वीर्यावतीः विश्वान् देवान् हविषा वर्धयन्ति अषाढा काममुपयान्तु यज्ञम् यस्मिन् ब्रह्माभ्यजयत् सर्वमेतत् अमुञ्च लोकमिदमूच सर्वम् तन्नो नक्षत्रमभिजिद्विजित्य श्रियं दधात्वहृणीयमानम् उभौ लोकौ ब्रह्मणा सञ्जितेमौ तन्नो नक्षत्रमभिजिद्विचष्टाम् तस्मिन् वयं पृतना सञ्जयेम तन्नो देवासो अनुजानन्तु कामम् शृण्वन्ति श्रोणाममृतस्य गोपाम् पुण्यामस्य उपशृणोमि वाचं महीं देवीं विष्णुपत्नीमजूर्याम् प्रतीचीमेनागुम् हविषा यजामः त्रेधा विष्णुरुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तच्छ्रोणैतिस्रव इच्छमाना पुण्यगुश्लोकम् यजमानाय कृण्वति अष्टौ देवा वसव सोम्यासः चतस्रो देवीरजराश्रविष्टाः ते यज्ञम् पान्तु रजसः पुरस्तात् संवत्सरेण ममृतगुं स्वस्ति यज्ञम् न पान्तु वसवः पुरस्तात् दक्षिणतोऽभियन्तु श्रविष्टाः पुण्यन्नक्षत्रमभि संविशाम मानो अराति रगशगुं सागन्न क्षत्रस्य राजा वरुणो धीराजः नक्षत्राणगं शतभिः षड्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः शतगुं सहस्रावेशजानि दत्तः यज्ञनो राजा वरुण उपायतु तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रगुं शतभिः षड्जुषाणं दीर्घमायुः प्रतिरद्भेषजानि अज एकपादुदगात् पुरस्तात् विश्वाभूतानि प्रतिमोदमानः तस्य देवाः प्रसवं यन्ति सर्वे प्रोष्ठपदासो अमृतस्य गोपाः बिभ्राजमानसंविधान उग्रः आन्तरिक्षमरुहदगन्ध्याम् तगुं सूर्यदेव मज्जमेकपादम् प्रोष्ठपदासो अनुयन्ति सर्वे अहिर्बुद्नियः प्रथमानेति श्रेष्ठो देवानामुतमानुषाणाम् तं ब्राह्मणा सोमपासोम्यासः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वार एकमभिकर्म देवाः प्रोष्ठपदास इति यान् वदन्ति ते बुद्धियं परिषद्य गुं स्तुवन्तः अहिगुं रक्षन्ति नमसोपसद्य पूषा रेवत्यैन्वेति पन्ताम् पुष्टिपति पशुपता वाचस्पत्यौ इमानि हव्या प्रयता जुषाणा सुगैर्नो यानैरुपयाताम् यज्ञम् क्षुद्रान् पशून् रक्षतु रेवतीनः गावो न अश्वागुम् अन्वेतु पूषा आनगुम् रक्षन्तौ बहुधा विरूपम् वाजगुम् सनुताम् यजमानाय यज्ञम् तदश्विनावश्वयुजोपयाताम् शुभङ्गमिष्टाौ सुयमेभिरस्वैः स्वं नक्षत्रगम् हविषा यजन्तौ मध्वा सम्पृक्तौ यजुषा समक्तौ यो देवानाम् विषजो हव्यवाहौ विश्वस्य दूता ममृतस्य गोपौ तौ नक्षत्रम् जुजुषाणोपयाताम् नमोऽश्विभ्याम् कृणुमोऽश्वयुग्भ्याम् आप पापानम्
भरणिर्भरन्तो तद्यमो राजा भगवान् विचष्टाम् लोकस्य राजा महतो महानि सुखं न पन्थामभयं कृणोतो यस्मिन्नक्षत्रे यम एति राजा यस्मिन्नेनमभयशिञ्चन्त देवा तदस्य चित्रगं हविषाय जाम आप पाप्मानं भरणिर्भरन्तो निवेशनी सङ्गमनि वसूनां विश्वारूपाणि वसून्यावेशयन्ति सहस्रपोषगं सुभगराणासाना आघन्वर्चसा संविधाना यत्ते देवा अदुर्भाग्यतेऽममावास्ये संवसन्तो महित्वा सा नो यज्ञं पिपृहि विश्ववारे रयिनो देहि सुभगे सुवीरम् ॐ शान्तिः शान्तिः शान्तिः।